समर्पयामि। अग्निनारायणाय नमः। अलङ्कारार्थे अक्षतान् समर्पयामि। अग्निनारायणाय नमः। हरिद्राणि सकलसौभाग्यद्रव्यं समर्पयामि। अग्निनारायणाय नमः। कालोद्भवपुष्पाणि समर्पयामि। अग्निनारायणाय नमः। धूपं समर्पयामि, दीपं समर्पयामि। नैवेद्यार्थे आञ्जनेयवेद्यं निवेदयामि। सत्यन्तर्तेन प्रयुज्यामि। ॐ ब्रह्मणे स्वाहा स्मरणमसि। ॐ ब्रह्मणे स्वाहा। उत्तराभूषणं समर्पयामि, हस्तप्रक्षालनं समर्पयामि, प्रक्षालनं समर्पयामि। पुरोत्पादनार्थे चन्दनं समर्पयामि। मुखवासार्थे भित्तिप्रदाम्बूलं समर्पयामि। सुवर्णपुष्पाक्षराणि समर्पयामि। परार्थे भित्तिप्रदाम्बूलं समर्पयामि। ॐ अग्निस्वविश्रावस्वन्तवे ब्रह्मणोत्तमम् अतोर्वाविश्रावयत्पादिपुत्रं वैश्वानराय विद्महे नारीराय धीमहि तन्नो अग्निः प्रचोदयात्। पूर्वस्वाग्निनारायणाय नमः। मन्त्रपुष्पाणि।